नमो नमः। अहं प्राणानन्दार्थ बेङ्गलूरुतः एकां कवितां प्रस्तोतुं गच्छामि। या ईदृशी अस्ति मातुलचन्द्रः। अस्य सारः तु एकः बालकः अस्ति, सः चन्द्रं दृष्ट्वा चिन्तां करोति। अरे मातुला चन्द्र, भवान् कस्मात् स्थानात् आगच्छति, कुतः पुनः गच्छति न एव बोधितुम् अहं शक्यः। भवान् किमर्थं मम गृहं न आगच्छति? किमर्थं मयि स्नेहं न करोति? एवं बहु प्रश्नं करोति। कविता ईदृशी अस्ति। कुत आगच्छसि मातुलचन्द्र, कुत्र गमिष्यसि मातुलचन्द्र, कुत आगच्छसि मातुलचन्द्र, कुत्र गमिष्यसि मातुलचन्द्र, अतिशय विस्तृत नीलाकाशः, नैव दृश्यते क्वचिदवकाशः, कथं प्रयास्यसि मातुलचन्द्र, कथं प्रयास्यसि मातुलचन्द्र, कुत आगच्छसि मातुलचन्द्र, कुत्र गमिष्यसि मातुलचन्द्र, कुत आगच्छसि मातुलचन्द्र, कुत्र गमिष्यसि मातुलचन्द्र, कथमायासि न भो मम गेहं, मातुल कीरसि कथं न स्नेहं, कदा गमिष्यसि मातुलचन्द्र, कदा गमिष्यसि मातुलचन्द्र, कुत आगच्छसि मातुलचन्द्र, कुत्र गमिष्यसि मातुलचन्द्र। बालकः पुनः वदति, कियन् विशाल आकाशः, कियन्तः तारकाः तत्र शोभन्ते, कीदृशं परिधानं तव, अतिसुन्दरं वस्त्रं तव। दयां कृत्वा मह्यम् एकं परिधानं प्रदेहि, एवं मातुलं सम्बोधयति। धवलं तव चन्द्रिकावितानं, तारकखचितं शीतपरिधानं, मह्यं प्रदास्यसि मातुलचन्द्र, मह्यं दास्यसि मातुलचन्द्र, कुत आगच्छसि मातुलचन्द्र, कुत्र गमिष्यसि मातुलचन्द्र, कुत आगच्छसि मातुलचन्द्र, कुत्र गमिष्यसि मातुलचन्द्र। बालकः बिभ्रतः भवति, किमर्थं मातुलः चन्द्रः न आयाति? अहं प्रार्थनां करोमि, परन्तु मदीयां प्रार्थनां सः न स्वीकरोति। हे मातुलचन्द्र, शीघ्रम् आगच्छतु, मम प्रीतिं वर्धयतु। एवं गायति। त्वरितमेहि मं श्रावय गीतिं, प्रियमतुलवर्धय मे प्रीतिं, किन्नायास्यसि मातुलचन्द्र,
किन्नाया शशिमातुलचन्द्र कुतः गच्छसिमातुलचन्द्र कुत्र गमिष्यसिमातुलचन्द्र कुतः गच्छसिमातुलचन्द्र कुत्र गमिष्यसिमातुलचन्द्र कुतः गच्छसिमातुलचन्द्र कुत्र गमिष्यसिमातुलचन्द्र यंग कविता एनसीईआरटी द्वारा प्रकाशितायां सप्तमी कक्षायां पुस्तके एव अस्ति। धन्यवादः।